नारायण कवचम्। राजोवाच येन गुप्तः सहस्राक्षः सवाहानरिसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्यम् बुभुजे श्रियम्। भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम्। यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यम् वर्माहम् तदिहैकमनाशृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः। कृतस्वाङ्गकरन्यासो मन्त्राभ्याम् वाग्यतः शुचिः। नारायणमयम् वर्म सन्नह्येद्भय आगते। पादयोर्जानुनोरूर्वोरुदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासम् ततः कुर्याद्द्वादशाक्षरविद्यया। प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु। न्यसेद्धृदय ओङ्कारम् विकारमनुमूर्धनि। षकारम् तु भ्रुवोर्मध्ये णकारम् शिखायान्यसेत्। वेकारम् नेत्रयोर्युञ्ज्यान्नकारम् सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गम् भडन्तम् तु सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानम् परम् ध्यायेध्येयम् षट्शक्तिभिर्युतम्। विद्यातेजस्तपो मूर्तिमिमम् मन्त्रमुदाहरेत्। हरिर्विदध्यान्मम सर्वरक्षाम्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारि चर्मासि गदेषु चापपाशाम् दधानोऽष्टगुणोऽष्टबाहुः। जलेषु माम् रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात्रिविक्रमः सोऽवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुन्यपतंश्च गर्भाः। रक्षत्वसौ मे ध्वनियज्ञकल्पस्वदंष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजो माम्। मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हासात्। दत्तस्वयोगादथ योगनाथः पायान् गणेशः कपिलश्च बन्धात्। सनत्कुमारोऽवतु कामदेवाद्धयाननो माम् पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्माम् निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्याद्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधाद्बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। माम् केशवो गदया प्रातरव्याद्गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्ण उदात्तशक्तिर्मध्यम् दिने विष्णुररीन्द्रपाणिः। देवो पराह्ने मधुहोग्रधन्वा सायम् त्रिधामावतु माधवो माम्। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यम् प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रम् युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तम्। दन्दग्धिदन्धग्ध्यरिसैन्यमाशु कक्षम् यथा वातसखो हुताशः। गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन्। त्वम् यातु धानप्रमथप्रेतमातृपिशाच विप्रग्रह घोरदृष्टीन्। धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वम् तिग्मधारासि वरारिसैन्यमीश प्रयुक्तो मम छिन्दि छिन्दि। चक्षूंषि शर्मन् शतचन्द्रछादय द्विषामघोनाम् हरपापचक्षुषाम्। यन्नो भयम् ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयम् सद्यो ये मे श्रेयः प्रदीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विष्वक्सेनस्य वाहनम्। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत्। सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानाम् विकल्परहितः स्वयम्। भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः। पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तादन्तर्बहिर्भगवान्नारसिंहः। प्रहापयन् लोकभयम् स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातम् वर्म नारायणात्मकम्। विजेष्यस्यञ्जसा येन दंशितो सुरयूथपान्। एतद्धारयमानस्तु यं यं पश्यति चक्षुषा। पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद्भयम् तस्य विद्याम् धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित्। इमाम् विद्याम् पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणया स्वाङ्गम् जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः। सवालखिल्यवचनादस्थीन्यादाय विस्मितः। प्राप्य प्राच्याम् सरस्वत्याम् स्नात्वा धाम स्वमन्वगात्। य इदम् शृणुयात् काले यो धारयति चाद्रुतः। तम् नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। श्रीशुक उवाच। एताम् विद्यामधिगतो विश्वरूपाच्छतक्रतुः। त्रैलोक्यलक्ष्मीम् बुभुजे विनिर्जित्य मृधे सुरान्। इति श्रीमद्भागवते महापुराणे अष्टादशसाहस्र्याम् संहितायाम् वैयासिक्याम् षष्ठस्कन्धे नारायणवर्मोपदेशो नामाष्टमोऽध्यायः।